नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। सा मे वाग्देवता निवसतु वदने सर्वदा सुप्रसन्ना। योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना। अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान् नमो भगवते पुरुषाय तुभ्यम्। अजामेकां लोहितशुक्लकृष्णां बहुवी प्रजा सृजमानां नमामः। अजायेतां जुषमाणां भजन्ते जहत्येनां भुक्तभोगान् नुमस्तान्। कपिलाय नमस्तिस्मै येनाविद्यो दधौ जगतिमग्ने कारुण्यात् सांख्यमयि नौरिव विहिता प्रतरणाय। सनकश्च सनन्दश्च तृतीयश्च सनातनः कपिलश्चासुरिश्चैव वोढुः पञ्चशिखस्तथा सप्तैते ब्रह्मणः पुत्राः सप्त प्रोक्ता महर्षयः। कपिलाय महामुनये मुनये तस्य शिष्याय चासुरये पंचशिखाय तथेश्वर कृष्णाय इते नमस्यामः। ओम नमः कपिलादिभ्यः सांख्यशास्त्र संप्रदाय कर्तृभ्य ऋषिभ्यो नमो महद्भ्यो गुरुभ्यः। दुःखत्रयाभिघाता जिज्ञासा तदपघातके हेतौ दृष्टे सा पार्था चेन्नैकान्तात्यन्ततो भावात्। एतावता ह्यः अस्माभिः विविध तुष्टीनाम् अतुष्टीनां विस्तरेण चर्चा कृता। अनन्तरं वस्तुतः ह्यः सिद्धीनां चर्चा एव विशेषतः प्रवृत्ता आसीत्। ततः परं सृष्टेः द्वैविध्यस्य प्रयोजनम् इत्यतः विचारस्य प्रारम्भः कर्तव्यः। वस्तुतः सिद्धयः मोक्षप्राप्तौ उपकारिकाः भवन्ति। मोक्षः इत्युक्ते प्राकृतबन्धात् मुक्तिः। अयं च प्राकृतः यः बन्धः भवति स बन्धः तत्र पुरुषे तस्य उपचारः इत्युक्ते प्रकृतिगत सुख दुःखादिकं पुरुषे तस्य छाया भवति। अपि च पुरुषस्य या चितिशक्तिः सा चितिशक्तिः तस्याः चितिशक्तेः छाया बुद्ध्यादिषु पतति। एवञ्च सम्प्रति यः विचारः अस्ति तर्हि अस्मात् मुक्तिः कथं स्यात् तत्प्रसङ्गतः सिद्धीनां विचारः कृतः। ऊहः शब्दोऽध्ययनं दुःखविघातास्त्रयः सुहृत्प्राप्तिर्दानं च सिद्धयोष्टौ सिद्धे पूर्वः अंकुशस्त्रिविधः इति उक्तम्। इत्युक्ते इतः पूर्वं प्रत्ययसर्गस्य उपक्रमावसरे
प्रत्ययसर्गः चतुर्विधः इति उक्तम्। 50 प्रत्ययसर्गाः तेषां चतसृषु श्रेणीषु अथवा चतुर्षु वर्गेषु तेषां परिगणना कृता। विपर्ययः, अशक्तिः, तुष्टिः, सिद्धिः इति। तन्मध्ये सिद्धेः पूर्वः विपर्यय, अशक्ति, तुष्टयः। अशक्ति मध्ये पुनः अतुष्टीनाम् असिद्धीनां च परिगणनं वर्तते। एवञ्च तेषाम् अंकुशत्वं कल्पितं। कुत्र अंकुशत्वं? यः अयं पुरुषस्य विवेकख्यातिं प्रति गमनं तत्र अंकुशः, तत्र प्रतिबन्धकत्वम्। अथवा सिद्धेः अंकुशः इति वा वक्तव्यं। सिद्धीनां प्राप्तौ अंकुशः। अत एव सिद्धयः गजिन्यः इव भवन्ति। यथा गजिनीम् अंकुशेन हस्तिपकः अंकुशेन गजिनीं नियन्त्रयति, तद्वदेव सिद्धिषु सिद्धीनां प्राप्तौ अथवा सिद्धीनामपि क्रमाग्रसरणे एते त्रयः अंकुशवत् आचरन्ति, अंकुशाः इव भवन्ति। अतएव पूर्वः सिद्धेः पूर्वः अंकुशः इत्यत्र सिद्धीः गजिनीत्वेन परिकल्प्य अंकुशत्वम् इत्यपि उच्यते। अथवा सिद्धेः पूर्वं ये उक्ताः ते अंकुशाः, तत्र पुनः प्रतिबन्धकत्वम् इति वा। एताः सिद्धयः अष्टौ भवन्ति, तत्र मुख्याः तिस्रः। त्रिविध दुःख निघातः विघातः, प्रमोदः, मुदितं, मोदमानः इति त्रितयस्य संज्ञा, पूर्वाचार्य कृता संज्ञा। आध्यात्मिक दुःख निवृत्ति रूपायाः सिद्धेः मुदितम् इति संज्ञा। आधि दैविक दुःख निवृत्तेः मोदमानः न, आध्यात्मिक दुःख निवृत्तेः प्रमोदः इति संज्ञा। एवमेव आधि दैविक दुःख निवृत्तेः मुदितम् इति संज्ञा, आधि भौतिक दुःख निवृत्तेः मोदमानः इत्येवं संज्ञा। एतासां तिसॄणां एताः तिस्रः सिद्धयः कदा लभ्यन्ते? विवेकख्यातिः यदा संभवति तदा। व्यक्ताव्यक्तज्ञ विज्ञानम् अथवा सत्त्वपुरुषान्यताख्यातिः अथवा विवेकख्यातिः। एतत् त्रितय शब्दत्रितयेन अत्र व्यवहारः। तत्रापि विवेकख्याति शब्दः आधिक्येन योगप्रकरणे एव उच्यते। अत्र तु व्यक्ताव्यक्तज्ञ विज्ञानम् अथवा सत्त्वपुरुषान्यताख्यातिः इत्येव उच्यते। एवञ्च प्रमोद मुदित मोदमान संज्ञकानां सिद्धीनां प्राप्तिः व्यक्ताव्यक्तज्ञ विज्ञानेन संभवति। तच्च व्यक्ताव्यक्तज्ञ विज्ञानं कथं संभवति इत्यत्र उक्तं पंचभिः सिद्धिभिः। ताः गौणाः सिद्धयः उच्यन्ते। ऊहः, शब्दः, अध्ययनं, दानं, सुहृत् प्राप्तिः, दानम् इति। तत्र आत्मावारे द्रष्टव्य, श्रोतव्यो, मंतव्यो, निदिध्यासितव्यः इत्यत्र श्रवण मनन निदिध्यासनानि एव सिद्धिरूपेण गण्यन्ते। श्रवणे प्रकारद्वयम् अथवा सोपानद्वयम् इति वा वक्तव्यम्। अध्ययनं गुरुमुखात् शास्त्रमुखात्,
अध्यात्म तत्त्वस्य अक्षरशः ग्रहणं तत् संभवति चेत् तारसिद्धिः इति उच्यते। तारम् इति तस्याः सिद्धेः संज्ञा। अधीतस्य अर्थः अवगतश्चेत् शब्दः इति उच्यते, तस्याः सुतारम् इति संज्ञा। एवमेव मननस्यापि द्वैविध्यम्। मननं तावत् ऊहः इति एकम्, सुहृत् प्राप्तिः इति द्वितीयम्। ऊहः इत्यत्र शास्त्रे अधीतेन अधीतैः अधीतैः तर्कैः अथवा अधीताभिः युक्तिभिः वस्तु व्यवस्थापनं स्वचित्ते एव दृढ़तया तस्य अवगमनम्। सुहृत् प्राप्तिः इत्यस्य एतस्य तारतारम् इति संज्ञा कृता। सुहृत् प्राप्तिः तस्य रम्यकम् इति संज्ञा कृता। स्वयं तर्कैः व्यवस्थापितस्य शास्त्रार्थस्य गुरु सतीर्थ सब्रह्मचारी इत्यादिभिः सह संवादेन तस्य दृढीकरणम् एतद् मननम्। अपि च अन्ते निदिध्यासनम् उच्यते। तत्र दानम् इत्यनेन तत्र दानशब्दस्य शुद्धिः इत्यर्थः। तत्र विविध उपायैः योगशास्त्रोक्तैः अष्टांगयोग प्रणाल्या ध्यान धारणा समाधि प्रभृतिभिः वासना संशय क्लेश कर्म विपाक आशयः एतैः सर्वैः मुक्तं ज्ञानं व्यक्ताव्यक्तज्ञ विज्ञानं यदा भवति, यदा वासना नश्यति, संशयः विपर्ययः क्लेशः कर्म विपाकः आशयः सर्वं नश्यति, केवलं शुद्धं ज्ञानम् उपजायते। तदेव तत्र दीर्घकाल नैरन्तर्य सत्कारासेवितो दृढभूमिः इति योगशास्त्रे उच्यते। विवेकख्यातिरविप्लवाहानोपायः इत्यपि उच्यते। तादृशं यद् ज्ञानं तत् दानशब्देन उच्यते। दानशब्दस्य शुद्धिः इति अर्थः। अत्र दानशब्दः दैप् शोधने इत्येतस्मात् धातोः निष्पन्नः। एतासां पंचानाम् अन्यथा व्याख्यानं माठरवृत्तिकारैः प्रस्तुतम्। तदपि व्याख्यानं दृष्टान्तदार्ष्टान्तिकमुखेन रुचिकरं युक्तियुक्तं च अस्ति, किन्तु तस्य खण्डनमेव विदधाति तत्त्वकौमुदीकाराः। वाचस्पतिमिश्रास्तु तत् खण्डयन्ति, यतः तत्र केचन दोषाः कल्पिताः भवन्ति। अपि च तत्र श्रुति प्रमाणं नास्ति। यत्तु वाचस्पतिमिश्रैः प्रकाशितं व्याख्यानं तत्र श्रुति प्रमाणं वर्तते, श्रोतव्यो मन्तव्यो निदिध्यासितव्य इति। माठरादिभिः तत्तु न कृतम्। अपि च तत्र माठरादिभिः यादृशः अर्थः स्वीकृतः तद्रीत्या सिद्धीनाम् अष्टत्वं न संभवेत् इत्यादिकं तत्र तैः आक्षिप्तं। तस्य विस्तरेण चर्चा अस्माभिः ह्यः एव कृता अस्ति। एवञ्च एभिः आभिः पञ्चभिः गौणसिद्धिभिः अविप्लवा विवेक ख्यातिः अथवा वासना संशय विपर्यय क्लेश कर्म विपाक आशय विनिर्मुक्त व्यक्ताव्यक्तज्ञ विज्ञानम सत्व पुरुषान्यता ख्यातिः उत्पद्यते। तेन मुक्ति संभवति। मुक्तिर्नाम मुक्तिः अथवा कैवल्यं संपद्यते इति वक्तव्यं। कैवल्यम् आत्यन्तिक दुःख निवृत्तिः। आत्यन्तिक दुःख निवृत्तिः त्रिविध दुःखस्य आत्यन्तिक निवृत्तेः तत् त्रिविधताः दुःख निवृत्तिरेव सिद्धिः इत्यपि उक्तम्। एतेन अष्टौ सिद्धयः उक्ताः। तासाम् अष्टसिद्धीनां विपर्यासाः भवन्ति। इत्युक्ते यत्र
एवं अध्ययनादिकं न संभवति, ऊहः ज्ञानम् इत्यादि न संभवति, तत्सर्वम् असिद्धिपदवाच्यं। ताः असिद्धयः तत्र अंकुशत्वेन परिगणिताः। एवं प्रतिपादनात् परं तत्र पुनः कश्चित् संशयः उत्पद्यते। सृष्टेः प्रयोजनं तु पुरुषार्थः। पुरुषार्थः नाम पुरुषस्य प्रयोजनं। पुरुषस्य पुनः किं प्रयोजनं? पुरुषस्य प्रयोजनद्वयमुक्तम्। एकं भोगः, प्रथमः भोगः, द्वितीयः अपवर्गः। इदानीं पूर्वपक्षी पृच्छति, भवता द्विविधः सर्गः, सृष्टिः द्विविधा स्वीकृता। एकं तु प्रत्ययसर्गः। प्रत्ययसर्गः नाम इदानीं येषां 50 वर्णनं कृतम्। एतेषां 50 बाह्य जगति पांचभौतिकी उपस्थितिर्नास्ति। एतासां 50 बुद्धिवृत्तीनां पांचभौतिकी स्थितिर्नास्ति, सर्वं बुद्धौ एव। अतः एते प्रत्ययसर्गाः इत्येव उच्यते। प्रत्ययसर्ग नाम बुद्धेरेव विकासः एतेषां। पंचभूतादिमुखेन सृष्टिर्नास्ति, अपि च भौतिकी सृष्टिः, तन्मात्र सिद्धिः सृष्टिः, तन्मात्र सर्गः इति उच्यते। तन्मात्राद् भूतादिमुखेन विकासः। इदानीं सर्गस्य अथवा सृष्टेः प्रयोजनं भवद्भिरुच्यते पुरुषस्य भोगः अथवा अपवर्गः। तर्हि तन्मात्र सर्गः अंगीक्रियते चेत् प्रत्ययसर्गः अनपेक्षितः। प्रत्ययसर्गः अंगीकृतश्चेत् तन्मात्र सर्गः अनपेक्षितः। उभयथा सृष्टिः कथं स्वीक्रियते, किं प्रयोजनम्? अतः तत्र कारिका आगता, न विना भावैर्लिङ्गं न विना लिङ्गेन भाव निर्वृत्तिः इति। न विना भावैः लिङ्गं न विना लिङ्गेन भाव निर्वृत्तिः। लिङ्गाख्यो भावाख्यस्तस्मात् द्विविध प्रवर्तते सर्गः इति। न विना भावैः लिङ्गं, लिङ्गं भावैः विना न, लिङ्गेन विना भाव निर्वृत्तिः न, तस्मात् लिङ्गाख्यः भागाख्यः इति द्विविधः सर्गः प्रवर्तते, द्विविधा सृष्टिः प्रवर्तते। लिङ्ग शब्देन अत्र पूर्वम् अस्माभिः यत् उक्तमासीत् महदादि सूक्ष्म पर्यन्तं लिङ्गम् इति, कारिकाकारेणैव तत्र निर्देशः दत्तः। भाव शब्दस्य प्रत्ययसर्गः अर्थः। इदानीं ये 50 प्रत्ययसर्गाः विचारिताः, विपर्यय अशक्ति तुष्टि सिद्धि, उच्यते भावैः विना लिङ्गस्य स्थितिर्नास्ति, लिङ्गं विना भावस्य स्थितिर्नास्ति। यदि भावाः न सन्ति, भावाः पूर्वम् उत्पद्यन्ते, एतत् सत्यं, यतः साक्षात् बुद्धेरेव विकारः खलु। भावाः न सन्ति चेत् लिङ्गमपि नास्ति। यतः लिङ्गस्य इत्युक्ते महदादि सूक्ष्म पर्यन्तस्य
अंतःकरण बाह्यकरण समन्वित सूक्ष्म शरीरस्य यत् संसरणं भवति। संसरणम् इत्युक्ते उपात्तम देहं परित्यज्य अन्यमन्यम उपात्तोपात्त देह त्याग पुरस्सरम अन्यान्य देह ग्रहणम अन्यान्य शरीर स्वीकारः संसरणम। संसरणस्य कारणमेव भावः, यानी मतुष्टिः अस्ति, असिद्धिः अस्ति, अतएव खलु अन्यं शरीरं पुनः परिगृह्णाति, नो चेत् कथम् अन्य शरीर परिग्रहः। अन्य शरीरस्य परिग्रहे अपि विपर्ययः कारणं, मोहः तमः तामिस्रः अन्धतामिस्रः अस्ति, अतएव अन्यान्य शरीरेषु क्रमेण संसरणं भवति। अपि च तस्मिन् शरीरे गत्वा अपि तस्य शरीरस्य निर्वाहः अपि भावद्वारा एव, प्रत्ययसर्गेण एव। प्रत्ययसर्गेण इत्युक्ते इदानीं कश्चित् बधिरः जायते, नाम तस्य सः दोषः तु प्रकटितो भवति स्थूलशरीरे। कश्चित् स्थावररूपेण जायते, कश्चित् पशुरूपेण जायते, भावः एव तत्र कारणम्। अतः लिंगं विना भावस्य निष्पत्तिर् भावं विना लिंगस्य निष्पत्तिर्न भवति, लिंगस्य संसरणं न भवति। अपि च भावानामपि लिंगमाश्रित्यैव स्थितिः। असिद्धिः इति कस्य वक्तव्यं, पुरुषस्य तु वक्तुं न शक्यते अपरिणामित्वात्, तदपि अग्रे विचार्यते। अतएव लिंग भावौ परस्परम आश्रितौ वर्तेते। तत्र वाचस्पति मिश्राः एवं कथयन्ति, तन्मात्र सर्गस्य पुरुषार्थ साधनत्वं स्वरूपं च न प्रत्यय सर्गाद् विना भवति। एतद् वाक्यं महत्वपूर्णमस्ति। तन्मात्र सर्गस्य पुरुषार्थ साधनत्वं, तन्मात्र सर्गो नाम इदानीमेव यत् अस्माभिः विचारितं, स्थूलभूतादिरूपेण अथवा सूक्ष्मभूतादिरूपेण या सृष्टिः प्रवर्तते, स्थूलसृष्टिः, तस्य पुरुषार्थ साधनत्वं यदस्ति तन्नाम एते स्थूल सूक्ष्म माता पितृजानि भूतानि यानि सन्ति शरीरादि रूपेण विकसितानि, तेषां तानि साधनानि भवन्ति। कुत्र साधनानि भवन्ति? पुरुषार्थे साधनं। पुरुषार्थ द्विविधः, भोगः अपवर्गः। अपि च स्वरूपं प्रत्यय सर्गस्य अथवा तत्र तन्मात्र सर्गस्य यत् स्वरूपम् उच्यते, तन्मात्र सर्गस्य इतोपि स्वरूप विषये अग्रिम कारिकासु विस्तारेण चर्चा क्रियते। इदानीं कश्चित् मनुष्य रूपेण जायते, कश्चित् वृक्ष रूपेण जायते, नाम दैव तिर्यक मानुषादि योनिषु संसरणं, तदेव तन्मात्र सर्गस्य स्वरूपं खलु। कश्चित् पुरुष मनुष्य रूपेण जायते, कश्चित् वृक्ष रूपेण जायते, कश्चित् देवलोके जन्म प्राप्नोति, तदेव तस्य स्वरूपं तन्मात्र सर्गस्य। एतत् तस्य यत् स्वरूपमस्ति, अपि च तेन पुरुषार्थस्य यत् साधनं क्रियते, भोगरूपस्य पुरुषार्थस्य वा भवतु अपवर्गरूपस्य वा भवतु,
तत् प्रत्यय सर्गम विना कथम संभवेत। एवमेव प्रत्यय सर्गस्य स्वरूपं पुरुषार्थ साधनत्वञ्च तन्मात्र सर्गादृते न संभवति इति उभयथा सर्ग प्रवृत्तिः इति तत्त्वकौमुदीकाराः वदन्ति। यथा तन्मात्र सर्गः प्रत्यय सर्गं विना पुरुषार्थ साधनं कर्तुं न शक्नोति, तथैव तस्य स्वरूपमपि प्रकटितं न भवति। भौतिक सर्गस्य तन्मात्र सर्गस्य विविध योनिषु जन्मादि तदपि न संभवति। तथैव प्रत्यय सर्गस्य यत् स्वरूपमुक्तं तदपि एतद् विना न संभवति। इदानीं पंचविपर्यया एव उच्यन्ते, रागद्वेषादयः, मोहः महामोहः इत्यादयः, अथवा अशक्तयः उच्यन्ते। अशक्तयः कस्य? इन्द्रियाणां, बुद्धेः। इन्द्रियाणि तन्मात्र सर्गमुखेनैव खलु प्रवर्तन्ते। अतः उभयं परस्परम् आश्रितम्। तदेव कारिकायाम् उच्यते, न विना भावैर्लिंगम न लिंगेन विना भावनिर्वृत्तिः अथवा भावनिष्पत्तिः इति। अतः द्विविधः सर्गः। एवंच एतावता प्रत्यय सर्गस्य विभाजनम् उक्तम्। प्रत्यय सर्गः 50 प्रकारकः इति प्रतिपादितम्। तर्हि तन्मात्र सर्गस्य कीदृशं तावत् कीदृशः भेदः? यत्किमपि शास्त्रमस्ति तत्त्वशास्त्रं विशेषतः, तत्त्वशास्त्रस्य द्विधा प्रवृत्तिर्भवति। एकं तु वर्गीकरणम्, अन्यत् विशेषीकरणम्। विपरीतं तत् प्रवर्तते, पूर्ण विपरीत प्रक्रिया। वर्गीकरणं विशेषाणां भवति, विशेषीकरणं वर्गीकृतानां भवति। इदानीं वृक्षः इत्युच्यते। समग्र प्रपंचे कोटिशः अथवा अर्बुदशः खर्वशः वृक्षाः सन्ति। मिलियन्स बिलियन्स ज्ञातुमेव न शक्यते तावत् प्रकारकाः वृक्षाः सन्ति। वृक्षः इति वर्गीकरणं कृतम्। इदानीं वृक्षस्य पुनः वर्गीकरणं क्रियते। पादपः, लता, गुल्मम्, इदानीं यावन्तः वृक्षाः सन्ति तान् सर्वान् विशिष्ट विशिष्ट वृक्षान् एतेषु वर्गेषु कुत्रापि स्थापनीयम्। अयं पादपो वा गुल्मो वा लता वा
एवमेव न्यायादिशास्त्रेष्वपि एवं पदार्थः इति उच्यते। सर्वमपि पदार्थपदवाच्यम्। तस्य पदार्थस्य इदानीं विशेषीकरणं क्रियते। विविध वर्गेषु भागः विशेषीकरणं न वर्गीकरणं क्रियते। संपूर्ण पदार्थानां जगति यावदस्ति तत्र पुनः सप्तपदार्थाः इति। सप्तपदार्थेषु इदानीं द्रव्यम् अस्ति। तर्हि द्रव्यस्य पुनः वर्गीकरणं क्रियते, नवविधाः। इदानीं नवविध द्रव्येषु एव जगति विद्यमानानां सर्वेषामपि विशेषद्रव्याणाम् अन्तर्भावः शक्यः। अतः पुनः वर्गीकरणं न कृतम्। इदानीं तु साक्षात् तस्य विशेष इदानीम् इदं द्रव्यं घटः अतः पृथिव्याम् अन्तर्भवति, पर्वतः पृथिव्याम् अन्तर्भवति, नदी जले अन्तर्भवति। तथैव अत्र आदौ प्रत्ययसर्गः तन्मात्रसर्गः इति वर्गीकरणं कृतम्। इदानीं प्रत्ययसर्गस्य पुनः वर्गीकरणं क्रियते, विपर्ययः, अशक्तिः, तुष्टिः, सिद्धिः। ततः परं तेषां विशेषीकरणं कृत्वा कियन्तः भवितुमर्हन्ति। इदानीं तन्मध्ये पुनः भेदाः अल्पभेदाः शक्याः। एवमेव प्रत्ययसर्गस्य यथा वर्गीकरणं कृतं तद्वत् यः तन्मात्रसर्गः उच्यते, भूतादिमुखेन सृष्टिः, तस्यापि विभाजनं वर्गीकरणम् अपेक्षितं खलु। अतः भूतसर्गविवरणं दीयते। तस्य वर्गीकरणं कथम्? आदौ त्रिधा वर्गीकरणं क्रियते। दैवः, तैर्यग्योनः, मानुषकः इत्येवं त्रिधा। एतत् त्रितय मध्ये पुनः दैवस्य अष्टधा, तैर्यग्योनस्य पंचधा, मानुषसर्गस्तु एकविध एव। अष्टधा देवयोनयः कथं? ब्रह्म, प्राजापत्य, ऐन्द्र, पैत्र, गान्धर्व, यक्ष, राक्षस, पैशाचाः। अत्र यक्ष इत्यस्य नागः इति लोकान्तरम् इति वदन्ति केचन। नाम नागः इत्येव तत्र वक्तव्यम् इति केचित् वदन्ति, केचन यक्षः भवतु इति वदन्ति। अत्र किञ्चित् मतद्वयमस्ति। उभयमपि स्वीकर्तुं शक्यते, अथवा यक्षाः एव नागरूपेण प्रचरन्ति इत्यपि केचित् वदन्ति। नागः यक्षश्च समान एव इत्यपि वदन्ति। तिर्यग्योनि अष्टविधः पंचविधः: पशु, मृग, पक्षी, सरीसृप, स्थावराः। तत्र पशुत्वं नाम मृगत्वात् किञ्चित् भिन्नम् इति द्विधा व्याख्यानं पुनः भवति। ग्राम्याः ये पशवः, गौः, अजः, अश्वः, अविः, मेषः, एते पशवः। आरण्याः मृगाः इति उच्यते। अथवा लोमवल्लाङ्गुलवत्वं, लोम विशिष्टलाङ्गुलं येषां वर्तते ते पशवः। अन्ये ते मृगाः। लोम विशिष्टलाङ्गुलाः येषां लाङ्गुलं येषामस्ति ते मृगाः। अन्ये पशवः। क्षुद्र जन्तवः ये सन्ति, मूषकादयः। एवं रूपेण एतस्य भौतिकसृष्टेरपि नाम शरीरादिमुखेन या सृष्टिः तस्यापि एवं रूपेण वर्गीकरणं क्रियते। इदानीम् अत्र उच्यते ऊर्ध्वलोकाः सन्ति। ऊर्ध्वलोकाः नाम भुवर्लोकमारभ्य
सत्यलोकान्ताः ये लोकाः ते सत्त्वविशालाः। तत्र सत्त्वमेव प्राधान्येन विराजते। भुवरलोकः, स्वरलोकः, तपोलोकः, सत्यलोकः, जनोलोकः, महर्लोकः एवं ये सन्ति। ब्रह्मलोक पर्यन्तम अथवा सत्यलोक पर्यन्तम। तत्र ब्रह्म, प्राजापत्य, इंद्र, पैत्र, गांधर्वाणां तत्रैव स्थितिः। यक्षाणामपि तत्र इति केचन वदन्ति, यक्षाणाम् अधोलोके स्थितिः इति केचित् वदन्ति। भूलोकाद् अधः ये पाताल, तलातल, रसातलादयः सन्ति, अतल, वितल, सुतल एते ये लोकाः सन्ति ते तमो विशालाः लोकाः। तत्र प्रायः यक्षराक्षसादीनां निवासः। यद्यपि ते तेषां नाम अयं यः या योनिः सा तु देवयोनिः, नाम सत्त्वप्रधाना योनिः वर्तते। अतः एव तत्र विविध ऐश्वर्याणि सन्ति यक्षराक्षसपिशाचादीनां, किन्तु तेषां तमोलोकेषु वासः। अतः तत्तद् योनितः मुक्तिमपि कामयन्ते। एवंच मध्ये यः मानुषः लोकः, भूलोकः इति उच्यते, सप्तद्वीपा वसुमती, जम्बूद्वीप, प्लक्षद्वीप इत्यादयः। इयं सप्तद्वीपा वसुमती रजोविशालः वर्तते, रजोविशाला वर्तते। अत्र रजसः प्राधान्यं, कर्मणः एव प्राधान्यमस्ति। अत्रैव तमो बहुल तैर्यक योनाः ये तिर्यक योनौ उत्पन्नाः ये सन्ति, अत्यन्तं मोह प्रधानाः ये सन्ति, तेषाम् अत्रैव स्थितिः। भोगार्थम् उपयुज्यन्ते, स्वयमपि रजप्रधानं तमः भवति इति कृत्वा स्वयमपि किञ्चित् कार्यादिकं कृत्वा भोगं सम्पाद्य अन्यां योनिं गच्छन्ति। पशुपृक्ष स्थावरादयः, पशुपक्षी मृग सरीसृप स्थावरादयः। तत्र ब्रह्मादि स्तंभ पर्यन्तः इति उच्यते। ब्रह्मादि स्तंभ पर्यन्तः इत्युक्ते स्तंभ शब्देन वृक्षादीनां ग्रहणं, नाम तृणमारभ्य ब्रह्म पर्यन्तं यावदस्ति सर्वमपि, हिरण्यगर्भ पर्यन्तं यावदस्ति सर्वमपि अस्मिन्नेव लोकत्रये, नाम रजोविशाले, तमोविशाले, सत्त्वविशाले प्रकाशितमस्ति, अत्रैव वर्तन्ते। ये तत्र ऊर्ध्व लोकेषु वसन्ति, सत्त्वविशाल लोकेषु वसन्ति, तेषां सत्त्वप्रधानतया क्रमेण अग्रे अग्रे ज्ञानादि संपादन द्वारा मुक्ति संभवः, विवेक ख्यातिः संभवेत्। ये तु तमो बहुलेषु लोकेषु वर्तन्ते, तेषां यक्षराक्षस पिशाचादीनां तेषां भिन्न भिन्न ऐश्वर्याणि सन्ति, विभूतयः सन्ति, किन्तु तेषु ऐश्वर्येषु एव ते मोहिताः सन्ति, मूढाः सन्ति।
अतः तेषां धर्मः ज्ञानं वैराग्यं न जायते, तत्रैव बद्धाः भवन्ति दीर्घकालम्, ऐश्वर्येण बद्धाः। कदाचित् देवानामपि एवं भवति, देवलोके वसतामपि तादृशं भवेत्, किन्तु सामान्यतः तत्र मोहः अल्पः भवति। ज्ञानमेव तत्र प्रधानतया, तेषाम् अग्रे अग्रे क्रमाग्रसरणं क्रममुक्तिः इत्यादि भवति। एतेषां तु तत्र बन्धनमेव मुख्यम्। तमो बहुललोके स्थितेः, तमो बहुललोकेषु तिष्ठन्ति इति कृत्वा। एतावता प्रत्ययसर्गोऽपि व्याख्यातः, भूतादिसर्गोऽपि व्याख्यातः। इदानीं तस्य भूतादिसर्गस्य ब्रह्मादिस्तंभपर्यन्तः संपूर्णः अस्मिन्नेव ऊर्ध्व मध्य अध अधोलोकेषु मूलगत लोकः इति उक्तं। मूलतः इति पातालादिलोकेषु स्थितानां ब्राह्म प्राजापत्य इंद्र पैत्र दैव गांधर्व यक्ष राक्षस पैशाचानाम् अपि च पशुपृक्ष मृग सरीसृप स्थावराणां मानुषाणां च सर्वेषाम् अत्रैव ग्रहणमस्ति। इदानीं तत्र पुनः भिन्न भिन्न विशेषीकरणं शक्यमस्ति, वर्गीकरणं तु एतावदेव भवितुमर्हति। एतस्याः सृष्टेः अपवर्ग साधना वैराग्य वैराग्योपयोगिनी दुःख रूपता अस्याः संपूर्णायाः सृष्टेः सत्त्वविशाला वा भवतु, तमोविशाला वा भवतु, रजोविशाला वा भवतु, संपूर्णा सृष्टिः दुःखरूपा एव वर्तते। अतएव अत्र वैराग्यं संजायते। तच्च वैराग्यम् अपवर्गे साधनं भवति। कथं तद दुःखरूपता तस्य? तत्र वदति जरामरणकृतं दुःखं प्राप्नोति चेतनः पुरुषः, लिंगस्या विनिवृत्तेस्तस्मात् दुःखं स्वभावेन। तत्र दैवपित्रादि शरीरेषु मानुष पश्वादि शरीरेषु विविधाः भोगाः तु संभवन्ति, किंतु जरा मरणकृतं दुःखम् अविशेषेण सर्वेषां भवति। तदेव अभिनिवेशः इति उच्यते। ऊर्ध्वलोकेभ्यः अपि च्युतिः तत्र शास्त्रसिद्धा। क्षीणे पुण्ये मर्त्यलोकं विशन्ति इत्यादि। एवंच जरामरणकृतं यद् दुःखं तत् सर्वेषामपि भवति इति तदेव संपूर्णायाः सृष्टेः दुःखरूपत्वम्। किंतु अत्र उक्तं दुःखं प्राप्नोति चेतनः पुरुषः। अरे चेतनः पुरुषः कथं दुःखं प्राप्नोति? स तु नित्यशुद्धबुद्धमुक्त स्वभावः। अतः अत्र पुनः उच्यते पुरुषः इत्युक्ते पुरीशेते इति पुरुषः। सूक्ष्म शरीरं यल्लिंगं महदादिलिंगं महदादि सूक्ष्म पर्यन्तं यल्लिंगम् अस्ति तत्र शेते इत्युक्ते तेन संबद्धो भवति यः पुरुषः चेतनः। सः चेतनः सन्नपि यथा पूर्वं दृष्टान्तः उक्तः, चौरस्य दलं चौर्यं कृत्वा गच्छति, साधुः तेन दलेन सह गच्छति चेत् स साधुरपि चौरत्वेन निगृहीतो भवति। तद्वत् महदादि सूक्ष्म पर्यंत लिंगेन साहचर्यवशात्
चेतनस्यापि पुरुषस्य लिंगगत दुःखेन दुःखम आपद्यते। कियत् पर्यन्तम् इदं दुःखम्? तत्र उच्यते लिंगस्याविनिवृत्तेस्तस्मात् दुःखं स्वभावेन। स्वभावेन एव दुःखं भवति। इदानीं पुरीशेते इति पुरुषः इत्युक्तं खलु। एकं गृहमस्ति, तस्मिन् गृहे कश्चित् वसति। गृहे अग्निदाहः संजातश्चेत् अनलः गृहं स्पृशति चेत् गृहे शयानस्य पुरुषस्यापि तापः अनुभूयते। तद्वत् लिंग शरीरेण संबद्धः यः चेतनः पुरुषः तस्यापि लिंग शरीरगतानि दुःखानि महदादि लिंग शरीरगतं नाम महदादि सूक्ष्म शरीर पर्यन्तं यद् दुःखादिकम् अनुभूयते तत् चेतने पुरुषेपि प्रतिबिम्बितं भवति। चेतनोपि दुःखितः इव भवति। साक्षात् दुःखितो न भवति, दुःखितः इव भवति। लिंगस्य यद् दुःखं सूक्ष्म शरीरादेः अंतःकरणादेः यद् दुःखं तद् आत्मनः इति तस्य भ्रमः एव, किन्तु तादृशः भ्रमस्तु जायते। कदा पर्यन्तं? तत्र उच्यते लिंगस्य अविनिवृत्तेः। यतः एतद् हेतुः। किमर्थं? यतः लिंगं न निवृत्तं तस्मात्। लिंग शरीरस्य सान्निध्यं तत्र अस्ति खलु, लिंग शरीरस्य निवृत्तिः न जाता, तस्मात् दुःखं स्वभावेन तस्य अनुभूयते, जरामरणकृतं दुःखम्। इति लिंगस्य अविनिवृत्तेः इति हेतुपरकम् इति वदन्ति। यावत्पर्यन्तं लिंगस्य विनिवृत्तिर्न भवति तावत्पर्यन्तं दुःखमिदम् इति अपरं व्याख्यानम्। पुनः उच्यते लिंगस्य अविनिवृत्तेः इदं दुःखं चेतनः पुरुषः प्राप्नोति। यतः लिंगं न विनिवृत्तम् इत्युक्ते महदादि सूक्ष्म पर्यन्तं यत् शरीरादिकम् अस्ति अथवा लिंगं यदस्ति तस्मात् पुरुषस्य मुक्तिः न संजाता। पुरुषः तेन सह संयुक्तः वर्तते, संपृक्तः वर्तते। अतः जरामरणकृतं दुःखं चेतनः पुरुषः प्राप्नोति इति एकविधं व्याख्यानम्। अथवा विनिवृत्तेः लिंगं यावत् विनिवृत्तं न भवति तावत् पर्यन्तं जरामरणकृतं दुःखं चेतनः पुरुषः प्राप्नोति इति द्विधा व्याख्यानम्। विनिवृत्तिर्नाम लिंग पुरुषयोः भेद ज्ञानम्। अहं मनोबुद्ध्यहंकार चित्तानि नाहम् इति यदुच्यते तदेव सत्वपुरुषान्यता ख्यातिः, तदेव विनिवृत्तिः। यावत्पर्यन्तं लिंग पुरुषयोः भेद ज्ञानं न जातं तावत्पर्यन्तं जरामरणकृतं दुःखम् इति एकं व्याख्यानम्। अथवा लिंग पुरुषयोः भेद ज्ञानस्य अभावात् चेतनस्य लिंगगत दुःखस्य अनुभवः। लिंगगतं यद् दुःखं तत् चेतनः आत्मनः इति भ्राम्यति तथा अनुभवति, एवञ्च दुःखं प्राप्नोति। इदानीं अयं यः विचारः तस्मिन् विचारे सः विचारः किञ्चित् विशिष्टतया चिन्तनीयः अस्ति। विशिष्टतया चिन्तनीयः इति किमर्थम् उच्यते? यतः अन्यान्य दर्शनापेक्षया अत्र किञ्चित् वैशिष्ट्यमस्ति। इयं सृष्टिरीश्वर कृता, ईश्वरः सृजति, जगत् सृजति।
इत्येव सामान्यः विश्वासः। सांख्याः तावत् ईश्वरस्य सृष्टिकर्तृत्वं न अङ्गीकुर्वन्ति। ईश्वरः सृजति इति न अङ्गीकुर्वन्ति। योगशास्त्रे ईश्वरस्य स्पष्टविचारः कृतः। क्लेशकर्म विपाकाशयैरपरामृष्टपुरुषविशेषः इत्युक्तम्। यः कदापि न पूर्वं न वा अनन्तरं क्लेशेन कर्मणा विपाकेन आशयेन वा परामृष्टो भवति। यः निरतिशयं सर्वज्ञः, यः पूर्वेषामपि गुरुः, तादृशः कश्चित् पुरुषः, अस्मादृश एव पुरुषः, किन्तु तस्य एतानि वैशिष्ट्यानि, स एव ईश्वरः इति उच्यते। स सृष्टिं करोति इति कुत्रापि न उच्यते। अन्येषु दर्शनेषु प्रायः सृष्टौ ईश्वरस्य विशेषतः न्यायादिशास्त्रे तु वर्तते एव। ईश्वरस्य अनुमाने एव सृष्टिकर्तृत्वमेव ईश्वरानुमाने प्रमाणम्। क्षित्यङ्कुरादिकं सकर्तृकं कृतकत्वात् घटवद् इत्यादि ईश्वर साधकं यद् अनुमानं वर्तते तत् सृष्टिकर्तृत्वम् आदाय एव अनुमीयते। ईश्वरः अस्ति इत्यत्र तदेव अनुमीतम्। अयमेव हेतुः। ईश्वरः अस्ति, तस्य हेतुः ईश्वरः सृष्टिकर्ता। सृष्टिकर्तृत्वेन रूपेण ईश्वरस्य अनुमानं क्रियते। अत्र तु उच्यते ईश्वरः अस्ति वा न वा इत्यत्र विचारः नास्ति। ईश्वरः सृष्टिकर्ता न भवति। अत्र बहवः एवं वदन्ति, सांख्याः निरीश्वराः इति वदन्ति। सांख्यसूत्रे ईश्वरासिद्धेः इति एकं सूत्रमपि अस्ति, किन्तु तत्र किञ्चित् अन्यथा एव व्याख्यानं प्रायः लोकेषु प्रसिद्धमस्ति। ईश्वरः नास्ति इति तथा न साक्षात् न उच्यते। ईश्वरः नास्ति इति ईश्वरासिद्धेः इति सूत्रस्यापि एतदेव अयमेव अर्थः। यदिदम् ईश्वरानुमानं यत् क्रियते, क्षित्यङ्कुरादिकं सकर्तृकं कृतकत्वात् घटवत्, तस्मिन् अनुमाने असिद्धिदोषः अस्ति इति प्रतिपादयति अनेन सूत्रेण। ईश्वरासिद्धेः इति ईश्वरानुमाने असिद्धिदोषोऽस्ति इति तस्य अर्थः। तन्नाम तत्र ईश्वरस्य अनुमितिः न सिद्धा इत्येव उच्यते। ईश्वरस्य अनुमितिर्न सिद्धा इत्युक्ते क्षित्यङ्कुरादिकर्तृत्वेन ईश्वरस्य सिद्धिः क्रियते खलु, तस्मिन् अनुमाने असिद्धिदोषोऽस्ति इति वक्तव्यम्। एतेन किं सिद्धम्? अनुमानेन ईश्वरः न सिद्ध्यति इत्येव उक्तम्। ईश्वरः अस्ति वा नास्ति वा इत्यत्र पुनः विस्तरेण चर्चा न कृता। योगशास्त्रे तु स्पष्टमुक्तमस्ति ईश्वरः अस्ति, किन्तु तस्य सृष्टिकर्तृत्वं नाङ्गीक्रियते। अयं विशेषः सांख्यानां योगिकानां च। अतः ये एवं वदन्ति ईश्वर सृष्टम इदं जगत्, अत्र पश्यन्तु, अस्माभिः आरम्भतः आरम्भदिनेपि ये विद्वांसः अत्र विषयम् उपस्थापितवन्तः ते अपि उक्तवन्तः सांख्यशास्त्रं सर्वेषु शास्त्रेषु तस्य स्पर्शो वर्तते। सर्वे तत्शास्त्रात् किञ्चित् किञ्चित् स्वीकृतवन्तः। इदानीं सत्कार्यवादं, पुरुषस्य बहुत्व सिद्धिः, एतत् सर्वम् अद्वैतेतर शास्त्रेषु, विशिष्टाद्वैतादिषु सर्वत्र यथा सांख्याः वदन्ति प्रायः तेनैव रूपेण ते तत्सिद्ध्यति, ते स्वीकुर्वन्ति, तद्रूपेणैव स्वीकुर्वन्ति। एवञ्च अद्वैते अयं प्रधान कारणतावादः निराक्रियते। प्रकृतेरेव सृष्टिर्भवति इत्यादि निराक्रियते। ब्रह्मणः एव सृष्टिर्भवति इति अद्वैतिनां मतम्। किन्तु
अन्यान् कांक्षन् अंशान् अद्वैतिनः अङ्गीकुर्वन्ति। तथैव इदानीं यदुक्तं ये द्वैतवादिनः सन्ति विशेषतः ते पुरुषबहुत्वादि विषये सांख्यस्य मतम् अङ्गीकुर्वन्ति, किन्तु अत्र सांख्यमतेन सह सर्वेषां विरोधः। ईश्वर नैयायिकानामपि विशेषतः ईश्वरस्य सृष्टिकर्तृत्वं नाङ्गीक्रियते। सृष्टिस्तु प्रकृतिकृता एव, अत्र तदुच्यते। इत्येषा प्रकृतिकृतो महदादि विशेषभूत पर्यन्त प्रतिपुरुष विमोक्षार्थं स्वार्थ इव परार्थ आरंभः। इत्येषा प्रकृतिकृतः, इत्येषः एषः नाम अयं यः सर्गः सः महदादि विशेषभूत पर्यन्तः महत्तत्वम् आरभ्य भूत विशेष भूतानि इति अस्माभिः उक्तमासीत्। अविशेषाः तन्मात्राणि, विशेषाः स्थूलभूतानि, येषाम् उपभोगः सम्भवति। सः अयं सर्गः प्रकृतिकृतः, द्वितीयार्धस्य प्रकृतिपुरुष प्रतिपुरुष विमोक्षार्थम् इत्यादि अग्रे विचारयिष्यामः। अयं सर्वोऽपि सर्गः प्रकृतिकृतो वर्तते। महदादिभूतपर्यन्तः सर्वोऽपि सर्गः प्रकृत्या एव कृतः, ईश्वरेण न। एतेन ईश्वरेण ईश्वरः सर्वं सृजति इति ये वदन्ति तेषां मतं परास्तम्। अपि च इदानीम् अद्वैतिनां यद् मतमस्ति ब्रह्म एव उपादानम्, तदपि निराक्रियते। प्रकृतिरेव उपादानं, प्रकृतेरेव सृष्टिर्जायते। यतः त्रिगुणात्मिका सृष्टिः, त्रैगुण्यं ब्रह्मणि संभवति इति कृत्वा त्रिगुणात्मकत्वात् प्रकृतिरेव अव्यक्त प्रधानमेव सर्वस्याः सृष्टेः कारणम्। किमर्थमेवम् उच्यते? यतः यद्यस्य कारणम्, एतत् सत्कार्यवाद प्रसंगे अस्माभिः उक्तमासीत्, कार्यं कारणात्मकं भवति। इदानीं ब्रह्म एव सर्वस्य उपादानम् इति उक्तं चेत् चेतनस्य अथवा चिद्रूपस्य ब्रह्मणः परिणामः अङ्गीक्रियते, अङ्गीकर्तव्यः खलु। यद्यपि अद्वैतिनः अत्र अन्यथा एव वदन्ति। अद्वैतिनः ब्रह्म उपादानम् इत्युक्ते ब्रह्मणः अस्य जगत सृष्टिः विवर्तते इत्येव उच्यते। विवर्तते, विवर्तः एव, परिणामं न स्वीकुर्वन्ति। अतः विवर्त स्वीकारात् तेषां मतं तदवस्थं तिष्ठति, किन्तु परिणामः यदि स्वीक्रियते तर्हि तु दोषः सम्भवति एव। अत्र तत्त्वकौमुदीकाराः खण्डयन्ति तु परिणामवादमाश्रित्य, कि ब्रह्मणः परिणामः जगत् इति यदि कश्चित् वदेत् तदाश्रित्य खण्डयन्ति। एतेषां कथनमस्ति ब्रह्मणः विवर्तः जगदस्ति इति वक्तुमेव न शक्यते। विवर्तः इत्युक्ते तु तत्तु जगतः कृते विवर्तत्वं वक्तुं न शक्यते। स्वरूपतः जगत् परिणामः एव कस्यचित् इत्येव अङ्गीकर्तव्यम् इत्यादि वदन्ति। त्रैगुण्यात्मकत्वं विवर्तः भवितुं नार्हति इति एतेषां मतमस्ति।
अत्र बहु विस्तरेण चर्चा अस्माभिः न क्रियते। तत्र अग्रे अग्रे उद्ग्रन्थेषु तस्य वेदान्तादिग्रन्थेषु अपि तस्य विचारं भवन्तः पठिष्यन्ति। तर्हि ब्रह्म एव उपादानम् अस्याः सृष्टेः इति मतं खण्डितं। अन्यथा ब्रह्मणः परिणामस्वीकारो कर्तव्यः, किन्तु चिति चेतनस्य परिणामः न भवति। एवञ्च ईश्वरः सृष्टेः कारणम् इति उच्यते वा? तर्हि ईश्वरोऽपि चेतनः, तर्हि ईश्वरस्यापि परिणामो न शक्यः। अतः किं वदन्ति, ईश्वरः प्रकृतिमधिष्ठाय सृजति। ईश्वरस्य सृष्टिकर्तृत्वं प्रकृतेः अधिष्ठानरूपेण इति उच्यते। तत्रापि एतदेव उच्यते, यः ईश्वरः चेतनः, यः चेतनसः अकर्ता, यः अकर्ता, स किमर्थं प्रकृतिम् अधिष्ठाय व्यापारं कुर्यात्, क्रियां कुर्यात्? यदि स कर्ता, तर्हि तस्य कर्तृत्व क्रियाफलमपि तेन भोक्तव्यं स्यात् खलु। अपि च सृष्टिः, ईश्वरः सृष्टिं करोति इति उच्यते चेत् तत्र पुनः ईश्वरस्य वैषम्य नैर्घृण्यादिकमपि स्वीकर्तव्यं भवति, ईश्वरस्य पक्षपातादिकमपि कदाचित् स्वीकर्तव्यं भवति। यद्यपि ये एतद् अङ्गीकुर्वन्ति ईश्वरः स्रष्टा, ईश्वरः एव सृष्टिकर्ता, ते एतस्य सर्वस्यापि खण्डनादिकमपि कुर्वन्ति, किन्तु संख्यानां मतम् इदमेव अस्ति, यदि ईश्वरः स्रष्टा भवति तर्हि सः कर्ता भवति, सृष्टिं करोति, तर्हि तस्यापि कर्मफलादि भोगः सम्भवेत्। तर्हि ईश्वरः किं करोति, ईश्वरस्य अस्तित्वस्वीकारे किं फलं, विशेषफलं फलविशेषः नास्ति। अतः एव ईश्वरस्य विषये चर्चापि अत्र न क्रियते। योगशास्त्रे क्रियते, अतः योगशास्त्रे तु प्रायोगिकरूपेण उच्यते कथं तत्र विवेकख्यातिः प्राप्तव्या, तस्य विस्तरेण चर्चा क्रियते। तत्र प्रसङ्गतः उक्तम्, ईश्वर प्रणिधानादपि विवेकख्यातिः लभ्यते इति उक्तम्। तर्हि स ईश्वरः कः? तदा ईश्वरस्य स्वरूपम् उक्त्वा तत्र निरतिशयं सर्वज्ञबीजम् इत्युक्तम्। स सर्वज्ञः पुरुषः, स एव एतत् ज्ञानं सर्वं प्रतिकल्पं निर्माणचित्तमधिष्ठाय सिद्धपुरुषेभ्यः प्रयच्छति अथवा साधकेभ्यः प्रयच्छति, तेन ज्ञानम् अग्रे सरति। तदेव तस्य कार्यमस्ति, तदेव तत् करोति, सः सृष्टिं न करोति। दुःखमय सृष्टेः मुक्तेः उपायं केवलम् उपदिशति केभ्यश्चित्। अतएव अयं सर्वोपि सर्गः प्रकृतिकृतः एव, न तत्र ब्रह्म उपादानं कारणं भवितुमर्हति, न वा ईश्वरः प्रकृतिम् अधिष्ठाय सृजति इति वक्तव्यम्। स्वभावतः प्रकृतिः प्रवर्तते, तस्य वैषम्य नाशात् सृष्टिः क्रमेण विकसति। किमर्थं सृष्टेः विकासः? प्रतिपुरुष विमोक्षार्थं, प्रत्येकं पुरुषाणां मोक्षार्थं प्रकृतिकृतः अयं सर्गः। प्रकृतिः किमर्थं सृजति, किं तस्य तर्हि प्रकृतेः किं? प्रतिपुरुष विमोक्षार्थं सर्गः भवति, पुरुषाणां मुक्तिः भवति। प्रकृतेः कः लाभः? प्रकृतेः लाभः नास्ति, प्रकृतेः परार्थः एव स्वार्थः।
पुरुषस्य भोगापवर्गौ एव प्रकृतेः प्रयोजनम् इति पूर्वम् आरम्भतः अस्माभिः विचार्यमाणमेव अस्ति। अतः स्वार्थ इव परार्थ आरंभः, अत्र आरंभ इति शब्दस्य सृष्टिः इति अर्थः। आरभ्यते सृज्यते इति आरंभः, सर्गः, सृष्टिः। अतः अयं सर्वोपि महदादि विशेष भूत पर्यन्तः आरंभः महदादि विशेष भूत पर्यन्तः आरंभः प्रकृतिकृतः। कः एषः? इदानीं पूर्वं यः उक्तः उभयथा महदादि विशेष भूत पर्यन्तः प्रत्यय सर्गोपि भौतिक सर्गोपि प्रति पुरुष विमोक्षार्थं प्रकृतिकृतः। अस्य आरंभस्य प्रयोजनं तु प्रतिपुरुष विमोक्षः। अपि च अयम् आरंभः परार्थः भवति, स्वार्थः इव। प्रकृतेः प्रयोजनं किमपि नास्ति, पुरुषस्य प्रयोजन सिद्ध्यर्थमेव आरंभः प्रवर्तते, सृष्टिः प्रवर्तते। अत्रैव पुनः गृहीताः भवन्ति सांख्याः। इदानीम् उच्यते, इदानीमेव भवान् उक्तवान् खलु ईश्वरो वा ब्रह्म वा किमपि नास्ति, तत्सर्वम् अनपेक्षितम् इत्यादि, स्वयमेव प्रकृति सृष्टिं करोति इति। ततः परमेव वदति भवान् स्वार्थः इव परार्थः इति वदति। स्वार्थः अथवा परार्थः यत्किमपि भवतु, तदर्थं कः प्रवर्तते? यः चेतनः स एव प्रवर्तते। प्रकृतिस्तु अचेतनः। अचेतना प्रकृतिः कथं स्वार्थं परार्थं वा समीहते, कथं परार्थं प्रवर्तेत? अतएव ईश्वराधिष्ठित प्रकृतिः सृष्टा सृजति इति वक्तव्यम्। ईश्वर एव प्रकृतिम् अधिष्ठाय सृजति इत्येव वक्तव्यम्। तर्हि प्रकृतेरधिष्ठाता सर्व प्रकृति महदादि सूक्ष्मभूत पर्यन्तं यद्यदस्ति तस्य सर्वस्यापि पुरुषः एव अधिष्ठाता भवति इति कृत्वा सर्वोपि पुरुषः सृष्टिकर्ता इति अङ्गीकर्तव्यं वा? ईश्वर तदेव अङ्गीक्रियताम्। किमर्थम् एकः कश्चित् ईश्वरः इति पृथक् स्वीक्रियते? तत्र उच्यते एवं पश्यतु, यः पुरुषः सर्वार्थदर्शी सर्वज्ञः स एव प्रकृतिम् अधिष्ठाय सृष्टिं कर्तुं शक्नोति, न तु ये प्रकृतिं न दृष्टवन्तः अथवा येषां ये प्रकृतौ बद्धाः तादृशानां प्रकृतिम् अधिष्ठाय सृष्टिकर्तृत्वं न युज्यते। यथा स तु संपूर्णतया प्रकृतिं न जानाति, आत्मस्वरूपमपि न जानाति। यः पूर्णतया प्रकृतिलीनः एव अस्ति अथवा कदापि प्रकृतिं न दृष्टवान्, तादृशस्य का गतिः? स तु प्रकृतिमेव न जानाति। स कथं अहं प्रकृतितो भिन्नः, प्रकृतिम् उपादानं कृत्वा मया सृष्टिः कर्तव्या इत्येव बोधः तस्य न जायेत। अतएव तादृशः कश्चित् एकः पुरुषः यः सर्वार्थदर्शी
स एव प्रकृतिम् अधिष्ठाय सृजति इति कृत्वा ईश्वरः सिद्धो भवति। अन्यथा अचेतनस्य प्रधानस्य सृष्टिकर्तृत्वं न युज्यते। अतः अत्र एते वदन्ति वत्सविवृद्धि निमित्तं क्षीरस्य यथा प्रवृत्तिरज्ञस्य पुरुष विमोक्ष निमित्तं तथा प्रवृत्ति प्रधानस्य। यदा धेन्वाः वत्सः जायते, गोः शावकः भवति, वत्सः भवति, तदा गवा भक्षितं तृणादिकं दुग्धत्वेन परिणामं प्राप्य स्तनमुखेन क्षरति। किमर्थं क्षरति? वत्सस्य पालनार्थम्। इदानीं भुक्तं यत् तृणादिकं जलादिकं तदचेतनं, तस्य यः परिणामः दुग्धरूपः सोऽपि अचेतनः, दुग्धमपि अचेतनम्। एवंच अज्ञस्य दुग्धस्य वत्सविवृद्धि निमित्तं यथा प्रवृत्तिर्भवति, तद्वदेव पुरुषाणां विमोक्षार्थं प्रधानस्य अज्ञस्य अचेतनस्यापि प्रवृत्तिर्भवति। तत्र अपरा अधिष्ठाता अनपेक्षितः अस्ति, चेतनः पुरुषः इत्यादि। एवंच यथा तृणजलादीनां दुग्धादिक्रमेण परिणामः जायते, तद्वदेव प्रकृतेरपि महदादिक्रमेण परिणामः जायते। तत्र वत्सस्य जन्म अभिप्रेरकं भवति। वत्सः यदा जायते तदा तदा एव दुग्धादिक्रमेण तृणादीनां परिणामः। अन्यथा तो तृणं सर्वदा एव धेनुः खादति, सर्वदा तो दुग्धं न स्रवति। यदा वत्सः जायते तदा एव। एवमेव पुरुषस्य अपि यदा प्रकृत्या संयोगः भवति तदा एव प्रकृतिः महदादिक्रमेण परिणामं प्राप्य पुरुषस्य विमोक्षार्थं प्रवर्तते। एवंच तत्र ईश्वरस्य ईश्वरः सांख्ये स्वीकृतो वा न वा इत्यादि विषये विचाराः एवं सन्ति। अपि च तत्र श्रुति प्रमाणमपि केचन अर्वाचीनाः आचार्याः उपस्थापयन्ति सांख्यस्य मते। किन्तु ईश्वरं विना एव, ईश्वराधिष्ठित प्रकृतिं विना अपि सृष्टिः सम्भवति इत्येव अत्र मतं तत्त्वकौमुदीकाराणाम्। अयं विषयः विशिष्य एव विचार्यते, अतः अस्मिन् विषये बहूनाम् अयं प्रश्नादिकमपि भवति, अपि च बहूनां तत्र विविध एतदपि भवति। अत्र
श्वः इतोपि किञ्चित् विस्तरेण चर्चां किञ्चिदपि करिष्यामः। बहु अयम् एकः विषयः चिन्तनीयः अस्ति। माठरवृत्तिकारः अत्यन्तं प्राचीनवृत्तिः, सर्वापेक्षा प्राचीना वृत्तिः इति केचन वदन्ति। अस्य सांख्यकारिकायाः सर्वापेक्षया प्राचीनं व्याख्यानमिदं। तत्र तु अयम् ईश्वर अनीश्वर विषयक विचार एव न कृतः। तत्त्वकौमुदीकारस्तु साक्षात् उक्तवान् ईश्वराधिष्ठित प्रधानं नास्ति इत्यादि, प्रधानस्य ईश्वर अधिष्ठाता ईश्वरो नास्ति इत्यादि साक्षात् उक्तवान्। किन्तु माठरवृत्तिकारः अस्मिन् विषये तूष्णीमेव तिष्ठति, सामान्यतया अर्थं विचार्य अग्रे गच्छति। अन्येपि व्याख्याकर्तारः अत्र केचन तूष्णीं भावम् अवलम्बन्ते, केचन किञ्चिदिव अस्पष्टमेव उक्त्वा गच्छन्ति। तत्त्वकौमुदीकारा एव केवलं साक्षात् अत्र ईश्वरस्य अपेक्षा नास्ति सृष्टिप्रकरणे इति साक्षात् वदन्ति। अतः वस्तुतः इदानीं सांख्यानां किं मतमस्ति इत्यपि चिन्तनीयम्। अपि च सांख्यप्रवचन भाष्यकारः अपि कुत्रापि साक्षात् विज्ञानभिक्षुः, सोऽपि कुत्रापि साक्षात् ईश्वरः नास्ति इति साक्षात् न वदति। ईश्वरानुमाने यः हेतुः स हेतुः असिद्धै दोषदुष्टः इत्येव वदति। तेन ईश्वरः नास्ति इति न सिद्ध्यति साक्षात् इति केचन वदन्ति। नाम ईश्वरः अनुमानेन गम्यो नास्ति इत्येव तेषां मतम्। ईश्वरस्य अस्तित्वं स्वीकर्तव्यं चेदपि यथा इदानीम् उक्तं परोक्षम् आगमात् सिद्धं, यद अनुमानेनापि न सिद्ध्यति तस्य आगमेन सिद्धिः, तद्वत् श्रुत्यादि उपदेशाद् ईश्वरः सिद्ध्यति इति मतमस्ति। अतः अयं कश्चित् विशिष्टः विचारः सांख्य दर्शने। अद्य एतावत् भवतु। श्वः पुनः अस्मिन् विषये इतः एव आलोचनस्य आरम्भो भविष्यति। इदानीं कस्यचित् किमपि प्रष्टव्यं चेत् प्रष्टुं शक्यते। अथवा अत्र समापयामः। ओम शांति शांति शांति। हरि ओम तत्सत्। श्री रामकृष्णार्पणमस्तु। स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः। रामकृष्णाय ते